येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यम्। अथ शब्दानुशासनम् अथ पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः। सिद्धः अस्ति वा विहान्? सर स्क्रीन् दृश्यते वा? सर न दृश्यते स्क्रीन। इदानीं दृश्यते वा? आं सर दृश्यते। क्रियादिभ्यश्ना क्रियादिभ्यश्ना तन्भुस्तुन्भुस्कन्भुस्कुन्भु स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुस् कुञ्भ्यश्नुश्च कुञ्भ्यश्नुश्च हलश्नश्शानज्झौ हलश्नश्शानझौ छन्दसि शायजपि छन्दसि शायजपि व्यत्ययो बहुलम् व्यत्ययो बहुलं लिङ्याशिष्यम् लिङ्याशिष्यं कर्मवत्कर्मणा तुल्यक्रियः कर्मवत्कर्मणा तुल्यक्रियः तपस्तपः कर्मकस्यैव तपस्तपः कर्मकस्यैव न दुहस्नुनमां यक्षिणौ न दुहस्नु नमः यच्छिणौ कुशिरजोः प्राचांश्यन् परस्मैपदं च कुशिरजोः प्राचांस्यन् परस्मैपदं च धातोः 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 तत्रोपपदं सप्तमीस्थम् तत्रोपपदं सप्तमीस्थं कृदतिं कृदतिं वासरूपो स्त्रियां वासरूपो स्त्रियां कृत्याः कृत्याः तव्यत्तव्यानीयरः तव्यत्तव्यानीयरः अचोयत् अचोयत् पोरदुपधात् ओरधुपधात् शकिसहोश्च शकिसहोश्च गदमदचरयमश्चानुपसर्गे गदमदचरयमश्चानुपसर्गे धन्यवादः. I am seeing Sneha also today. Sneha Bhagini, how are you? I am good, Mahadaya. So, are you ready to tell? Mahadaya. Avadyapanyavarya Avadyapanyavarya Garhya Panitavyanirodheshu गर्ह्यपणितव्यानिरोधेषु Vahyankaranam वह्यङ्करणम् Aryaswami Vaishyayoho आर्यस्वामिवैश्ययोः Upasarya Kalya Prajane उपसर्याकाल्या Ajaryam Sangatam अजर्यं सङ्गतम् Vadasupi Kyapcha वदस्सुपिक्यप्च
भुवो भावे भुवो भावे भुवो भावे हनस्त च हनस्त च हनस्त च येतिस्तुषास् एतिस्तुषास् एतिस्तुषास् वृदृजुषः क्यप् वृद्रजुषः क्यप् वृद्रजुषः क्यप् ऋदुपधात् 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 चाक्लृपि श्रुतेः चाक्लृपिचितेः चाक्लृपिचितेः चाक्लृपि क्लृपि ओन्लि क्लृपि नास्ति क्लृपि चिरुतेः चाक्लृपिचितेः चाक्लृपिचितेः ईचखनः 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 भ्रियोसंज्ञायाम् भ्रियोसंज्ञायाम् मृजेर्विभाषा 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 राजसूयसूर्यमृषोद्य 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 रुच्यकुप्य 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 कृष्टपच्य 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 अव्यथाः अव्यथाः अव्यथ्याः थ्याः वा? भिद्योद्ध्यो नदे भिद्योद्यौ नदे भिद्योद्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे पुष्यसिद्ध्यौ नक्षत्रे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीयजित्या विपूय विनीयजित्या विपूय विनीयजित्या मुञ्जकल्कहलिषु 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 प्रत्यपिभ्यां ग्रहेश्छन्दसि प्रत्यपिभ्यां ग्रहेश्छन्दसि प्रत्यपिभ्यां ग्रहेश्छन्दसि पाद पदास्वैरिबाह्या पक्ष्येषु च पदास्वैरिबाह्यापक्ष्येषु च पदास्वैरिबाह्यापक्ष्येषु च विभाषाकृवृषोः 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 युग्यञ्च पत्रे युग्यं च पत्रे युग्यं च पत्रे महोदय I think there's someone unmute. अन्यतरस्याम् अमावस्यदन्यतरस्याम् छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्यखन्यखान्यदेवयज्ञापृच्छ्य मर्यस्तर्याध्वर्यखन्यखान्यदेवयुज्यापृच्छ्य मर्यस्तर्याध्वर्यखन्यखान्यदेवयज्ञापृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्य स्ताव्य उपचाय्य प्रडानि प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रणानि प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रणानि ऋहलोर्ण्यत् ऋहलोर्ण्यत् ओरावश्यके
ओरावश्यके ओरावश्यके आसु युवपि रपि लपि त्रपि चमश्च आसु युवपि रपि लपित्रपि चमश्च आसु युवपि रपि लपित्रपि चमश्च आनाय्यो नित्ये आनाय्यो नित्ये आनाय्यो नित्ये प्रणाय्यो सम्मतौ प्रणाय्यो सम्मतौ प्रणाय्यो सम्मतौ पायसान्नाय्यनिकाय्यधाय्याः पायसान्नाय्यनिकाय्यधाय्याः पायसान्नाय्यनिकाय्याधाय्याः मानहविर्निवाससामिधेनीषु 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 क्रतौ कुण्डपाय्यसञ्चाय्यौ क्रतौ कुण्डपाय्यसञ्चाय्यौ क्रतौ कुण्डपाय्यसञ्चाय्यौ अग्नौ परिचाय्योपचाय्यसमूह्याः अग्नौ परिचाय्योपचाय्यसमूह्याः अग्नौ परिचाय्योपचाय्यसमूह्याः चित्याग्निचित्ये च चित्याग्निचित्ये च चित्याग्निचित्ये च नुल्तृचौ नुवुल्तृचौ नुवुल्तृचौ नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः नन्दिग्रहिपचादिभ्योऽल्युणिन्यचः नन्दिग्रहिपचादिभ्योऽल्युणिन्यचः इगुपधज्ञा प्रीकिरः कः इगुपधज्ञा प्रीकिरः कः इगुपधज्ञा प्रीकिरः कः आतश्चोपसर्गे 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 पाघ्राध्माधेट् दृशशः पाघ्राध्माधेर्दृशशः पाघ्राध्माधेर्दृशशः अनुपसर्गाल्लिम्पविन्दधारिपारिवेद्युदेजि अनुपसर्गाल्लिम्पविन्दधारिपारिवेद्युदेचि अनुपसर्गाल्लिम्पविन्दधारिपारिवेद्युदेचि चेति साति साहिभ्यश्च चेति साति साहिभ्यश्च चेति साति साहिभ्यश्च ददाति दधात्योर्विभाषा ददाति दधात्योर्विभाषा ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्यो नः ज्वलिति कसन्तेभ्यो नः ज्वलिति कसन्तेभ्यो नः शाद्व्यधा शाद्व्यधाश्रुसंस्रवतीर्णवसा पुनरेकवारं वदति वा? श्याद्व्यधा श्याद्व्यधाश्रु संस्रवतीर्णवसा स्याद्यथाश्रुसंस्रवतीर्णवसा स्याद्यथाश्रुसंस्रवतीर्णवसा अवहृलिह श्लिशश्वशश्च अवहृलिह श्लिषश्वशश्च अवहृलिह अवहृलिह श्लिषश्वशश्च उत्तमम् दुन्योरनुपसर्गे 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 विभाषाग्रहः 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 गेहेकः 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 शिल्पिनिष्वुन् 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 गस्थकन् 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 नुट् च न्युच्च न्युच्च ह्रश्च व्रीहिकालयोः हश्च व्रीहिकालयोः हश्च व्रीहिकालयोः
पृसृल्वः समभिहारे उन् पृसृल्वः समभिहारे उन् पृसृल्वः समभिहारे उन् आशिषि च आशिषि च प्रत्ययो मुण्डविदान् दीपजनक्रियादिभ्यः प्रत्ययो मुण्डविदां दीपजनक्रियादिभ्यः प्रत्ययो मुण्डविदां दीपजनक्रियादिभ्यः अवद्ययुग्यं च स्याद्यथादश अवद्ययुग्यं च स्याद्यथादश अवद्ययुग्यं च स्याद्यथादश इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः धन्यवादः धन्यवादाः उत्तमं सम्यक् उक्तम् So now I will give the class to Amogha to practice. So people who want to practice can raise your hands. Amogha अस्ति वा? अस्मि। केचन जनाः कण्ठस्थीकरणं कृतवन्तः ते यावदुक्तवन्तः तदग्रे वदिष्यन्ति। अस्तु। ये तत्र पुस्तकं दृष्ट्वा वदन्ति तेषां कृते क्रमेण कर्तुं शक्यते। अस्तु। यदि तैः अपि पूर्वं 20 सूत्राणि उक्तानि तर्हि अग्रे तैः आरम्भं कर्तुं शक्यते। एवं तत्र क्रमः स्थापयामः। अस्तु आरम्भं करोतु। शंकर भाई। Actually, I've chanted till 40. I've read. Okay. Then. Anantaram. No, 41 तः वदतु इदानीं किमपि नास्ति। विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकया रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसि स्लि लुङि श्लेषि च शल इगुपधादनिटः सः श्ल इगुपधादनिटः अनिटः क्षः अस्तु अनिटः क्षः श्लिष आलिङ्गने न दृशः निश्रिदृसृभ्यः कर्तरि चङ विभाषा गेट्ष्व्योः विभाषा देट्ष्व्योः गुपेश्छन्दसि नोनयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्ति ख्यातिभ्यः अङ ख्यातिभ्यो अङ लिपिसिचिह्वश्च आत्मनेपदेष्वन्यतरस्यां पुषादिद्युताद्यलृदितः परस्मैपदेषु सर्तिशास्त्यर्तिभ्यश्च ईरितो वा जृस्तम्बुं मृचुं लुचुर्
luchu, gruchu, gluchu, glunchvishbyascha, ग्लुञ्चुष्विभ्यश्च glunchushvibhyascha, krumrudru ruhibhyschandasi, चिन्ते पदः धन्यवादः धन्यवादः. सम्यक् उक्तम्. I'm not able to see properly. Sorry about it. Okay, thank you. अस्तु चिन्ता नास्ति. देवव्रत आं महोदय, अहं विंशतितः उक्तं महोदय, कण्ठस्थम्. 20तः उक्तवान् वा? आं महोदय. तर्हि इदानीम् 41तः वक्तव्यम्. अस्तु महोदय. वदतु. 20 पर्यन्तम् उक्तवान् इत्यर्थः 21तः आम्. तेन वक्तव्यम्. अस्तु महोदय, धन्यवादः. मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततोस्तेभ्यो निच. एकनिमिषं महोदय. धातोरेकाचो हलादेः क्रियासमभिहारे यङ् नित्यं कौटिल्ये गतो लुपसदचरजपदः दशगृभ्यो भावगर्हायां सत्यापपाशरूपवीणास्तूलश्लोकसेनालोमत्वच वर्मवर्णचूर्णचुरादिभ्यो निच हेतुमति च कण्ड्वादिभ्यो यक् उपोधूपविच्छिपणिपनिभ्य आयः ऋतेरीयङ् कमेर्णिङ् आयादय आर्तधातुकेव सनाद्यन्ताधातवः शतासीलृटोः सिब्बहुलं लेटि कास् प्रत्ययादाममन्त्रे लिटि इजादेः गुरुमतो नृच्छः दययासश्च इजादेः गुरुमतो नृच्छः इजादेश्च गुरुमतो नृच्छः. सम्यक् वा महोदय? गुरुमतो नृच्छः तत्र स्ट्रेस् आं महोदय. गुरुमतो आं महोदय. नृच्छः. इजादेश्च गुरुमतो नृच्छः. इजादेश्च गुरुमतो नृच्छः. सम्यक् महोदय. दययासश्च उषविदजागृभ्योऽन्यतरस्यां व्रीहिबृह्रुवां स्लुवच्च पञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां धन्यवादः महोदय. उमा चेतन. आं महोदय. कथितः. आं महोदय. 41 पर्यन्तं विद 41 पर्यन्तं वक्तव्यं वा? From 21 to 40. Okay. No, I am asking. From 21 to 40, you want to check? Yes, please. Okay, you can start. उच्चभाण्डचीवराण्णिं मुण्डमिश्रश्लक्षलवणं व्रतवस्त्रहलकलकृतस्तुस्तेभ्यो निच् धातोरेकाचो हलादे पुनः मुण्डमिश्रश्लक्षलवण व्रतवस्त्रहलकलकृतस्तुस्तेभ्यो निच धातोरेकाचो हलादे क्रिया समभिहारे यङ् नित्यं कौटिल्ये गतौ लुपसदचर जपदः दशगृभ्यो भावगर्ह्यायां सत्यापपाशरूपवीणातुलश्लोकसेनालोमत्व च वर्मवर्णचूर्णचुरादिभ्यो निच हेतुमति च
खण्डवादिभ्यो यक गुपुधूपविक्षिपणिपनिभ्य आयः ऋतेरीयं कमेर्णिं आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यताशीलृलुटोः सिब्बहुलं लेटि कास्प्रत्ययादाममन्नित्रे लिटि इजादेश्च गुरुमतो नृच्छ दयायासश्च उशविदजाग्रभ्योऽन्यतरस्यां बीह्रीबृहुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि धन्यवादाः सम्यक् उक्तम् धन्यवादः महोदय सल्लालपद्मावती भगिनी चत्वारिंशत् पर्यन्तः वदामि 1:40 वा वदामि अस्तु विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनायां चिकायां रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसे श्ली लुनि श्ले शिच शल इगुपदादनिटः सः श्रिश आलिङ्गने नादृशः निश्रीदृश्रुभ्यः कर्तरिचन् विभाषाधेष्व्याहो स्योः विभाषधेष्व्योः गुपेश्छन्दसे नो नयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्तिख्यातिभ्योऽङ् लिपिसिचिह्वश्च आत्मनेपदेष्वन्यतरस्यां पुष्पादिद्युताद्लुदितः परस्मैपदेषु सर्तिशास्त्यर्तिभ्यश्च इरितो वा जुरुस्तम्बुं मृचुं लुचु गुरुचु ग्लुंचु क्षम्यतां स्तम्बु मृचु म्लुचु ग्रुचु ग्लुचु ग्लुंचुष्विभ्यश्च क्रूद्रूरुहिभ्यश्छन्दसि चिन्ते पदः दीपजनबुधपूरितायिप्ययिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च नारुदः धन्यवादाः श्रीकृति नारायण अस्तु महोदय भगिनी एक पूर्वकक्षायां विंशति प्रथमतः 20 पर्यन्तं उक्तवती अहं प्रथमतः 20 पर्यन्तम् उक्तवती इदानीम् 21तः 24 पर्यन्तं मया वक्तव्यं 40 अस्तु नारायणेन किं वक्तव्यम् अहमपि 20तः अहम् 1तः 20 पर्यन्तं वक्तव्यम् अस्तु नारायणेन 1तः वक्तव्यं श्रीकृत्य 21तः वक्तव्यं तावदेव किल नारायण आदौ प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिज्किद्भ्यः सन् मान् बदधांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः च काम्यच्च उपमानादाचारे कर्तुः क्यङ्सलोपश्च भृशादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहिताडिदाज्भ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्पभ्यामुद्गमने शब्दवैरकलहाभ्रकन्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रणः क्यच पुच्छभाण्डजीवराण्णिं मुण्डमिश्रश्लक्ष्मल्लवलव्रतवस्त्रफलकलकृततूस्तेभ्यो च धातोरेकाचो हलादेः क्रियासमभिहारे यङ् नित्यं कौटिल्ये गतौ लुपसदचर जप जभदः दश गृभ्यो भावगर्हायां
हेतु लुपसदचर जप जभदः दश गृभ्यो भावगर्हायां सत्यापपाशरूपवीणातूलश्लोकसेना सेनालोमत्वच वर्म वर्णचूर्णचुरादिभ्यो णिच हेतुमति च कण्वादिभ्यो यक गुपूधूपविच्छिपणिपणिभ्य आयः ऋतेरीयङ् कमेर्निङ् आयादय आर्धधातुके वा सनाद्यन्ताधातवः अलम् स्वीकृत्य महोदय मया नोक्तं महोदय भवत्या एव उक्तं वा? न इदानीं श्रीकृतिः वदति। सत्यम्, इदानीं भवती वदति। न पूर्वमपि अहमेव उक्तवती महोदय। एकविंशतितः अहमेव उक्तवती इदानीम् अहं भवती एव अस्तु तर्हि अनुवर्तते। सनाद्यन्तधातवः कमेर्निङ् आयादय आर्धधातुके वा सनाद्यन्ताधातवः स्यतासीलृटोः सिद्बहुलं लेटि कास् प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां भीह्निभ्रुहुवांश्नुवच्च कमेर्निङ् भ्रीह्रीभ्रुहुवांश्नुवच्च क्रीञ्चानुप्रयुज्यते लिटि। अभवत् महोदय। अस्तु, अग्रे जानकी राजाराम भगिनी। नमस्ते महोदय। एकविंशतितः 40 पर्यन्तं वदामि वा? 21 पर्यन्तम् उक्तवती। अस्तु। मुण्डमिश्र श्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्तेभ्यो निच धातोरेकाचो हलादिः क्रियासमभिहारे यङ् नित्यं कौटिल्ये गतौ नित्यं कौटिल्ये गतौ लुपसदचर जप जभदः दश गृभ्यो भावगर्हायां सत्यापपाशरूपवीणातूलश्लोकसेना लोमत्वच वर्म वर्णचूर्णचुरादिभ्यो निच हेतुमति च कण्वादिभ्यो यक बुभूधूपविच्छिपणिभ्य आयः ऋतेरीयङ् कमेर्णिङ् आयादयार्धधातुके वा सनाद्यन्ताधातवः लिपि सनाद्यन्ताधातवः स्यतासिलृटोः सिब्बहुलं लेटि कास् प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृक्षः उषविदजागृभ्योऽन्यतरस्यां भीह्री भ्रुहुवांश्लुवच्च क्रीञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्याम्। अग्रे अनुवर्तयामि वा? अलं भगिनि। नमस्ते। गीता कृष्णमूर्ति भगिनि। गीता कृष्णमूर्ति। अस्तु महोदय, अहं दृष्ट्वा एव वक्तुं शक्नोमि महोदय, क्षम्यताम्। चिन्ता नास्ति। कुतः महोदय? प्रारम्भतः वा अतः अग्रे वा? Any sutras before? Long before when the class started. So which sutra did you tell? Do you remember? First, okay. No, I narrated from first till the 20th. Then you the can class continue started. from 21. That was the only time when I narrated. You can continue from 21 then. 21, Mahoday? Yes. Yeah. Shri Gurubhyo Namaha. Munda Mishra Shlakshna Lavana Vrata Vastra Halakala Krita Tustebhya Niche Dhato Eka Halade Kriya Sama Bihare Yang Nityam Kautilye Gatau Lupasadachara Japa Jabha Daha Dasha Grubhya Bhavagarhayam Satyapapasha Rupa Veena Tula Shloka Sena Lomatvacha
वर्म वर्ण चूर्ण चुरादिभ्य निच हेतुमति च कण्वादिभ्य यक् कण्वादिभ्य यक् गुपु धूप विच्छि पणि पनिभ्य आयः ऋते यः. How to say this, Mahoday? Rute? Ruteriyang. Ruteyang kamehning. Ruteriyang. Ruteyang, right? Ruteriyang. Ruteyang, right? And Punaha? kame. Sorry? Till that sutra again. Ruteyang. रकारम् अस्ति तत्र रेफः अस्ति किल ऋतेरियङ् ऋतेरियङ् कर्मणिङ् आयादयः कमेर्णिङ् I always leave this रेफा आयादय आर्धधातुके वा सनाध्यन्तादातवः स्यतासि लुटोः सिप् बहुलं लेटि कास्प्रत्ययादमन्त्रे लिटि इजादे च गुरुमत अनृच्छः. स्क्रॉल करो तो कृपया महोदय. अनृच्छः दयायासश्च उषविद जागृभ्य अन्यतरस्य भीह्री भृहुवां श्लवच्च कुञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वन्तु इति अन्यतरस्याम्. अग्रे धन्यवादः. अलं भगिनि. धन्यवादः. धन्यवादः महोदय. बालकृष्णन् महोदय. बालकृष्णन् महोदय. बालकृष्णन् महोदय. सम्पूर्णं वदामि महोदय. एकं क्षणं भगिनि. न श्रूयते भगिनि. अस्तु अस्तु. बालकृष्णन् महोदय. अस्तु भवामि. कस्मादारभ्य महोदय कृपया. दासी लुटोः. From which sutra महोदय? कस्मात् महोदय कृपया वदतु. Okay, tell from 41. विदां कुर्वन्त तरस्याम् अभ्युत्त सावहान्त तदनहान्त चिगयांस मया पावयां Balakrishnan Mahodaya, your voice किमपि is न not audible. श्रूयते. It is very feeble. किञ्चित् दोषः अस्ति. कथं करणीयमिति अहं न Now जानामि. it is proper. Audio? Now I can hear you. श्रूयते महोदय इदानीं? अधुना श्रूयते. न दृष्टः. Again it is not audible. Mahodaya, you are not audible. Again you are not audible.
You are not audible. You are not audible. Mahodaya, you are not audible. Mahodaya. Mahodaya. अस्मि You are not audible again. महोदय किञ्चित् दोषः अस्ति इति कारणेन मां क्षम्यतां कथं चिन्ता नास्ति। इति अहं न जाने इदानीम् अस्तु अन्यस्य सहायम् आवश्यकं मह्यं अस्तु now actually I think you are speaking away from the system. अधुना श्रूयते भवतां ध्वनिः अधुना सम्यक् श्रूयते यदा पारायणं क्रियते तदा एव सम्यक् न श्रूयते। पारायणं कुर्वन् समये न श्रूयते वा? आमाम् इदानीं श्रूयते। इदानीम् अहम् अतिसमीपम् आगच्छामि। करणीयं वा मया? हा करोमि महोदय अन्यकेन। Again you are not. I think you have to face the system and chant. When you are turning your head towards your left, at that time the voice is not catching, I guess. So only at the time of telling, reciting. Yes, now it is okay. When you tilt your head a little to the left and when you chant, the voice is not audible. इदानीं प्रयत्नं करोमि। अधुना वदतु। अधुना प्रयत्नं करोमि। वदतु। I heard till Iritova after that. कस्मात् आरभ्य? 58 त्रिस्तम्भु। 57 अष्टपञ्चाशत् अस्तु महोदय। 58 तत्र न दृश्यते, 62 अस्ति, 58 अदासम्। 58 वदामि एकवारं। विंशत् तम्बुश्च शम्भुश्च गृच्छुग् लुच्छुग् लुङ्गिक् शिभ्यश्च त्रिमृद् रुहिभ्यश् छन्दसि चिन्ते पदहास धीव झन भुद पूरिधायिभ्यो अन्त्यातरस्यां च अचत् कर्म धन्यवादः। अलं महोदय धन्यवादः। राघवेन्द्र राम राम बालकृष्ण महोदय अलं धन्यवादः। श्रूयते महोदय? कृपया श्रूयते। कृपया चिन्ता नास्ति, इदानीं श्रुतं सम्यक् उक्तं। धन्यवादः। राघवेन्द्र महोदय फ्रॉम विच सूत्र? जनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्म कर्तरि दुहश्च न रुधः तपोनुतापे च चिण्भावकर्मणोः सार्वधातुके यक् कर्तरिषप् दिवादिभ्यश्यन् वाभ्राशभ्लाशभ्रमुक्रमुक्लमुत्रसि त्रुटिलशः यसोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोन्यतरस्यां तनुकरणे तक्षः तुदादिभ्यशः रुदादिभ्यश्नं तनादिकृञ्भ्य उः धिन्विकृण्म्यो रच प्र्यादिभ्यश्ना स्तम्बुस्तुम्बु स्कम्बुस्कुम्बु स्कुइभ्यश्नुश्च हलश्नशानज्झौ छन्दसि शायदपि। धन्यवादः। उमामेश्वर महोदय வேற சைஸ்ல இருக்கு। महोदय वदामि। नमो गुरुभ्यः। अहं पुस्तकं दृष्ट्वा एव वदामि। चिन्ता नास्ति।
अलहस्नश्चानज्जौ छन्दसि यजपि व्यत्ययो बहुलं लिङ्ग्या शिष्यं कर्मवत्कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुह न दुहस्नु न मां यच्किणौ कृषिरजोः प्राचां यक्षिणौ स्यन् परस्मै पदं च धातोः तत्रोपपदं सप्तमे स्थं कृदतिं वासरूपो स्त्रियां कृच्याः तव्यत्तव्यानीयरः अचो यत् होरदुपधात् शकिसहोच्च गदमदचरयमच्छानुपसर्गे ಧನ್ಯವಾದ अवज्यपुण्यवर्ण्या ಧನ್ಯವಾದ ಧನ್ಯವಾದ. धन्यवादः महोदय. ನೆಕ್ಸ್ಟ್ ಸಂಪೂರ್ಣಂ ಭಗಿನಿ. महोदय एकविंशतितः महोदय. धन्यवादः. मुण्डमिश्र श्लषण लवण व्रत वस्त्र खल खल कृत दुस्दोभ्यो निचे धातो रेखाचो महोदय पुनः वदतु महोदय. तूस्तेभ्यो व्रत ओ वस्त्र हल कल कृत तूस्तेभ्यो तूस्तेभ्यो निचे धातो रेखाचो हलादे हलादे के क्रिया क्रिया समभिहारे यंग नित्यं कौटिल्ये गतौ लुप सद चर जप जब दह दश कृभ्यो भाव गर्हायां संताप पाश रूप वीणा तूल श्लोक सेना लोभ त्वच वर्ण वर्ण चूर्ण चुरादिभ्यो निचे हेतु मति च कंवादिभ्यो यक कुपू धूप विच्छि पनि पनिभ्य आयः ऋतेरियंग कमेनिंग आयादया अर्धधातु केवा सनाद्यन्ता धातवः स्यथासि लुटोः सिंबहुलं लेटि कास् प्रत्ययाताम मंत्रे लिठि इजादेश्च गुरुमथो नृचः दयायासश्च उष विद जागृभ्यो अन्यतरस्या बीहि ब्रूह्वां श्लुवच्च कृञ्ज्वा कृञ्चानु प्रयुज्यते लिटि विदां कुर्वन्ति वत् अन्यतरस्यां धन्यवादः महोदय. श्रीविद्या. Can I Ram? Can I start from Sutra number 81? Okay. You may start. You start. Srividya, you can start from. I think you have already told Dinvikram you are 81. Say you start. Okay. छन्दसि शायदपि व्यत्ययो बहुलं लिङ्ग्या शिष्यं कर्मवत्कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुनस्तु न मायक्किणौ रुचिरजोः प्राचां श्यं परस्मै पदं च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यत्तव्यानि यरः अजोयत् होरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे पण्यवर्ग्यागस्य पणितव्यानि रोधेषु बाह्यं कारणं. श्रीविद्या अलमरु. धन्यवादः. सम्यक् उक्तं. नेक्स्ट लाली.
नमस्ते महोदय, श्रूयतां वा? नमस्कारः। आमां श्रूयते। I'm standing for the first time, so from 1. Okay. You can start. Thank you, Mahoday. प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिश्किद्भ्यः सन मान् बेदधान् शान्भ्यो दीर्घश्चाभ्यासस्य धादौ कर्मणः समानकर्तृगादिच्छायां वा सुप आत्मनः क्यज काम्यच्च उपमानादाचारे कर्तृक्यं सलोपच्च प्रसादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिडाश्भ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्दतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्य करणे सुखादिभ्य कर्तृवेदनायां नमो वरिवश्चित्रं केच पुच्छभाण्डचीवराण्यङ् मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृतस्तुस्तेभ्यो निच धादोरेकाजो हलादे अलं भगिनि। क्रियास्। धन्यवादः, सम्यक् उक्तं। थैंक यू। पद्मा भगिनी। आं महोदय। महोदय श्रूयते वा? श्रूयते वा? श्रूयते भगिनि। अस्तु। एकविंशतितः वदामि वा अथवा 22तः यत्र सा स्थगितवती ततः? एकविंशतितः वा? 21 अभवत् खलु इदानीं? 22तः वदामि वा अथवा प्रथमतः? 21तः वदतु। अस्तु। मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्राहलकल कृततूस्तेभ्यो निच धातोरेकाचो हलादेः क्रियासमभिहारेयं नित्यं कौटिल्ये गतौ लोपसदचर जप जप दशगृभ्यो भावगर्हायां सत्यापापश रूपवीणातूलश्लोकसेनालोम त्वच वर्म वर्णचूर्ण चुरादिभ्यो निच हेतुमति च कण्वादिभ्यो यक उपोदूपविच्छिपणि पनिभ्यः आयः ऋतेरीयं कमेर्निं आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यतासि लृलुटोः सिब्बिहुलन्लेटि सिब्बहुलं लेटि कास्प्रत्ययादामन्त्रे लिटि कास्प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां ब्रीह्रीबृहुवां श्लुवच्च क्रैचानुप्रयुज्यते लिटि विदङ्कुर्वन्त्विन्त्यन्यतरस्यां विदाङ्कुर्वन्त्विन्त्यन्यतरस्यां उत्तमम्। अलं। धन्यवादः। अस्तु। शीतल भगिनी।
महोदय अहं प्रथमवार उक्तवती प्रथम प्रथम सूत्रेषु प्रथमतः वदति वा? प्रथमतः वदामि। अस्तु। प्रत्ययः परश्च आद्युदात्तश्च अनुदत्तौ सुप्पितौ गुप्तिज् किद्भ्यः सन् मान्वददान् सान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच् काम्यच्च उपमानादाचारे कर्तुक्यं सलोपश्च वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादि डाज्भ्यक्यश् कष्टाय क्रमणे कर्मणो रोमन्थ तपोभ्यां वर्तिचरोः वाष्पोस्माभ्यामुद्वमने। सम्यक् वा महोदय? बाष्पोष्मभ्याम् उद्वमने। बाष्पोस्माभ्याम् उद्वमने। उद्वमने। शब्द वैर कलहाभ्र कण्व मेघेभ्यः करणे मेघे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश चित्रं क्यच पृच्छ भाण्ड जीवराण अणिं मुंडमिश्र जीवराण्णिं पुनः पुच्छ भाण्ड जीवराणिं. It is heard like aning, it is chivaranning. जीवराणिं. You are telling something different. I am unable to grasp that. जीवराणिं. तावदेव. अस्तु, मुण्डमिश्र. अलम्. धन्यवादः. We'll end today's class with this. सर्वेभ्यः धन्यवादाः. लोकाः समस्ताः सुखिनो भवन्तु. येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. धन्यवादाः. अग्रिमकक्षायां पुनः मेलिष्यामः. धन्यवादः. अग्रिमकक्षा श्वः एव. श्वः पुनः मेलिष्यामः.